श्रीगणेशाय नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्रीगुरुभ्यो नमः। ॐ नमो नारायणाय। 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 ॐ भृतगं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। हरि ओम, सुप्रभातम. Today we will be completing the complete Sahasranamam. 108 shlokas will be completed today. Maybe some 5 minutes extra we may have to take, so please be with us. Tomorrow and day after we will complete the Phalashruti, and the last day we will chant the whole Vishnu Sahasranama, Dhyana Shloka, Sahasranama and Phalashruti once completely, and a few announcements will be there on the last day. Please be with us. Now we start the chanting of the 15 shlokas which we did yesterday and then proceed further. ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये. Shloka 76. I'm sure you have your book with you. भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः एकोनैकः सवक्कः किं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमशून्यो घृताशीरचलश्चलः अमानीमानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो वृषोद्युतिधरः सर्वशस्त्रभृतांवरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः
चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा शुभांगो लोकसारंगः सुतन्तुस्तन्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविज्जयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनोऽनिलः अमृतांशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः न्यग्रोद्धोदुम्बरोऽश्वत्थश्चाणूरान्ध्रनिषूदनः सहस्रार्चिः सप्तजिह्वः सप्तैधा सप्तवाहनः अमूर्तिरनघोचिन्त्यो भयकृद्भयनाशनः अणुर्बृहत्कृशस्थूलो गुणभृन्निर्गुणो महान् अधृतस्वधृतस्वास्यः प्राग्वंशो वंशवर्धनः. Please repeat. भारभृत्कथितो योगी भारभृत्कथितो योगी भारभृत्कथितो योगी योगीशः सर्वकामदः योगीशः सर्वकामदः योगीशः सर्वकामदः भारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमश्रमणः क्षामः आश्रमश्रमणः क्षामः आश्रमश्रमणः क्षामः सुपर्णो वायुवाहनः सुपर्णो वायुवाहनः सुपर्णो वायुवाहनः आश्रमश्रमणः क्षामः सुपर्णो वायुवाहनः भारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमश्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो धनुर्धरो धनुर्वेदो धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः दण्डो दमयिता दमः दण्डो दमयिता दमः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः
अपराजितः सर्वसहो, अपराजितः सर्वसहो, अपराजितः सर्वसहो, नियन्ता नियमो यमः, नियन्ता नियमो यमः, नियन्ता नियमो यमः, अपराजितः सर्वसहो नियन्ता नियमो यमः, धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः, अपराजितः सर्वसहो नियन्ता नियमो यमः, सत्त्ववान् सात्विकः सत्यः, सत्त्ववान् सात्विकः सत्यः, सत्त्ववान् सात्विकः सत्यः, सत्यधर्मपरायणः, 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 सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः, अभिप्रायः प्रियार्होर्हः, अभिप्रायः प्रियार्होर्हः, अभिप्रायः प्रियार्होर्हः, प्रियकृत् प्रीतिवर्धनः, प्रियकृत् प्रीतिवर्धनः, प्रियकृत् प्रीतिवर्धनः, अभिप्रायः प्रियार्होर्हः प्रियकृत् प्रीतिवर्धनः, सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः, अभिप्रायः प्रियार्होर्हः प्रियकृत् प्रीतिवर्धनः, विहाय सगतिर्ज्योतिः, विहाय सगतिर्ज्योतिः, विहाय सगतिर्ज्योतिः, सुरुचिर्हुतभुग्विभुः, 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 विहाय सगतिर्ज्योतिः सुरुचिर्हुतभुग्विभुः, रविर्विरोचनः सूर्यः, रविर्विरोचनः सूर्यः, रविर्विरोचनः सूर्यः, सविता रविलोचनः, सविता रविलोचनः, सविता रविलोचनः, रविर्विरोचनः सूर्यः सविता रविलोचनः, विहाय सगतिर्ज्योतिः सुरुचिर्हुतभुग्विभुः, रविर्विरोचनः सूर्यः सविता रविलोचनः, अनन्तो हुतभुग्भोक्ता, अनन्तो हुतभुग्भोक्ता, अनन्तो हुतभुग्भोक्ता,
सुखदो नैकजोऽग्रजः सुखदो नैकजोऽग्रजः सुखदो नैकजोऽग्रजः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदामर्षि अनिर्विण्णः सदामर्षि अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः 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 अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः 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 कपिलः कपिरप्ययः कपिलः कपिरप्ययः Some of the versions have got Kapiravyayah, but Kapirapyayah seems to be a better version. So, we will be sticking to Kapirapyayah. Kapilah Kapirapyayah Sanatanatamah Kapilah Kapirapyayah Swasti daswasti krit swasti swasti dah swasti daswasti krit swasti swasti daswasti krit swasti swasti daswasti krit swasti swasti bhuk swasti dakshinah swasti bhuk swasti dakshinah swasti bhuk swasti dakshinah swasti daswasti krit swasti swasti bhuk swasti dakshinah sanatanatamah kapilah kapirapyayah swasti daswasti krit swasti swasti bhuk swasti dakshinah. When we chant together, after swasti there should be a cut and then we should start. Swasti daswasti krit swasti swasti bhuk swasti dakshinah sanatanatamah kapilah kapirapyayah swasti daswasti krit swasti swasti bhuk swasti dakshinah araudrah kundali chakri araudrah kundali chakri araudrah kundali chakri vikram yurjita shasanah
विक्रम्यूर्जितशासनः विक्रम्यूर्जितशासनः आरौद्रः कुण्डलीचक्री विक्रम्यूर्जितशासनः शब्दातिगः शब्दसहः शब्दातिगः शब्दसहः शब्दातिगः शब्दसहः शिशिरः शर्वरीकरः शिशिरः शर्वरीकरः शिशिरः शर्वरीकरः शब्दातिगः शब्दसहः शिशिरः शर्वरीकरः आरौद्रः कुण्डलीचक्री विक्रम्यूर्जितशासनः शब्दातिगः शब्दसहः शिशिरः शर्वरीकरः अक्रूरः पेशलोदक्षो अक्रूरः पेशलोदक्षो अक्रूरः पेशलोदक्षो दक्षिणः क्षमिणाम्बरः दक्षिणः क्षमिणाम्बरः दक्षिणः क्षमिणाम्बरः अक्रूरः पेशलोदक्षो दक्षिणः क्षमिणाम्बरः विद्वत्तमो वीतभयः विद्वत्तमो वीतभयः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः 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 विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः अक्रूरः पेशलोदक्षो दक्षिणः क्षमिणाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः उत्तारणो दुष्कृतिः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः पुण्यो दुःस्वप्ननाशनः पुण्यो दुःस्वप्ननाशनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो वीरः रक्षणः सन्तो वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः जीवनः पर्यवस्थितः जीवनः पर्यवस्थितः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः
वीरहारक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीः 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 जितमन्युर्भयापहः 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 अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापहः चतुरस्रो गभीरात्मा चतुरस्रो गभीरात्मा चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः विदिशो व्यादिशो दिशः विदिशो व्यादिशो दिशः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापहः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मीः अनादिर्भूर्भुवो लक्ष्मीः अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः सुवीरो रुचिराङ्गदः सुवीरो रुचिराङ्गदः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादिः जननो जनजन्मादिः जननो जनजन्मादिः भीमो भीमपराक्रमः भीमो भीमपराक्रमः भीमो भीमपराक्रमः जननो जनजन्मादिर्भीमो भीमपराक्रमः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता आधारनिलयो धाता आधारनिलयो धाता पुष्पहासः प्रजागरः पुष्पहासः प्रजागरः पुष्पहासः प्रजागरः आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः ऊर्ध्वगः सत्पथाचारः
सत्पथाचारः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः प्राणदः प्रणवः पणः प्राणदः प्रणवः पणः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः प्रमाणं प्राणनिलयः प्रमाणं प्राणनिलयः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः प्राणभृत् प्राणजीवनः प्राणभृत् प्राणजीवनः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा तत्त्वं तत्त्वविदेकात्मा तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः जन्म मृत्युजरातिगः जन्म मृत्युजरातिगः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवः स्वस्तरुस्तारः भूर्भुवः स्वस्तरुस्तारः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः सविता प्रपितामहः सविता प्रपितामहः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञो यज्ञपतिर्यज्वा यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञाङ्गो यज्ञवाहनः यज्ञाङ्गो यज्ञवाहनः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद् यज्ञकृद् यज्ञी यज्ञभृद् यज्ञकृद् यज्ञी यज्ञभृद् यज्ञकृद् यज्ञी
यज्ञभुग्यज्ञसाधनः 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 यज्ञभृद्यज्ञकृद्यग्नि यज्ञभुग्यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्यं यज्ञान्तकृद्यज्ञगुह्यं यज्ञान्तकृद्यज्ञगुह्यम् अन्नमन्नाद एव च अन्नमन्नाद एव च remember annamannada and you have to cut and say eva cha. All right, annamannada eva cha यज्ञान्तकृद्यज्ञगुह्यमन्नमन्नाद एव च यज्ञान्तकृत्यज्ञगुह्यमन्नमन्नाद एव च यज्ञभृद्यज्ञकृद्यग्नि यज्ञभुग्यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्यमन्नमन्नाद एव च आत्मयोनिस्वयञ्जातो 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 वैखानः सामगायनः वैखानः सामगायनः वैखानः सामगायनः आत्मयोनिस्वयञ्जातो वैखानः सामगायनः देवकीनन्दनस्रष्टा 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 क्षितीशः पापनाशनः क्षितीशः पापनाशनः क्षितीशः पापनाशनः देवकीनन्दनस्रष्टा क्षितीशः पापनाशनः आत्मयोनिस्वयञ्जातो वैखानः सामगायनः देवकीनन्दनस्रष्टा क्षितीशः पापनाशनः शङ्खभृन्नन्दकीचक्री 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 शार्ङ्गधन्वागदाधरः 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 शङ्खभृन्नन्दकीचक्री शार्ङ्गधन्वागदाधरः रथाङ्गपाणिरक्षोभ्यः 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 सर्वप्रहरणायुधः सर्वप्रहरणायुधः
सर्वप्रहरणायुधः सर्वप्रहरणायुधः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः शङ्खबृन्नन्दकी चक्री शार्ङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नमः इति सर्वप्रहरणायुध ॐ नमः इति सर्वप्रहरणायुध ॐ नमः इति. With this, the 1000 names Sahasranama concludes. But in Sampradaya, this shloka is always chanted along with the last one as a conclusion. All right, we will learn this. Vanamali gadisharngi Vanamali gadisharngi Vanamali gadisharngi Shankhi chakri chanandaki Shankhi chakri chanandaki Shankhi chakri chanandaki Vanamali gadisharngi Shankhi chakri chanandaki Shriman Narayano Vishnuhu Shriman Narayano Vishnuhu Shriman Narayano Vishnuhu. Here many people chant Shriman Narayano Vishnuhu. That is incorrect. It must be Shriman Narayano. All right. Shriman Narayano Vishnuhu Vasudevo Bhirakshatu Vasudevo Bhirakshatu Vasudevo Bhirakshatu Shriman Narayano Vishnur Vasudevo Bhirakshatu Vanamali gadisharngi Shankhi chakri chanandaki Shriman Narayano Vishnur Vasudevo Bhirakshatu Shri Vasudevo Bhirakshatu Om Nama Iti Shri Vasudevo Bhirakshatu Om Nama Iti Shri Vasudevo Bhirakshatu Om Nama Iti. Sahasranama portion is completed. We will now chant the last 18 shlokas together. Yes. As I said, we might take 5 minutes more or so, whatever it is. Please be with us. Bharabhrit Kathito yogi yogishas sarvakamadah ashramashramanah kshamas suparno vayuvahanah dhanurdharo dhanurvedo dando damayita damah
अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्होर्हः प्रियकृत्प्रीतिवर्धनः विहाय सगतिर्ज्योतिर्सुरुचिर्हुतभुग्विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदामर्षी लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरप्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्ति स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्री विक्रम्यूर्जितशासनः शब्दातिगः शब्दसः शिशिरः शर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापहः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मीसुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृद्यज्ञी यज्ञभुग्यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्यमन्नमन्नाद एव च आत्मयोनिस्वयं जातो वैखानः सामगायनः देवकीनन्दनः स्रष्टा क्षितीशः पापनाशनः शङ्खबृन्नन्दकी चक्रीशार्ङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नम इति सर्वप्रहरणायुध ॐ नम इति. That is only once. वनमाली गदी शार्ङ्गी शङ्खी चक्री च नन्दकी
श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु. Very many times, or most of the time, this shloka is chanted 3 times. When we chant together, this shloka is normally chanted 3 times, and then Shri Vasudevo Bhirakshatu Om Nama Iti. With this, we have completed the Sahasranama Stotra part of it. Tomorrow and day after, we will be completing the Phalashruti. All right. For those who have not yet registered with our WhatsApp number, please do register. And please be in the group. Many people left group. That is okay. We should not be worried about people who left the group, but they will be missing lot of good things, lot of good learning. Therefore, please join the WhatsApp. Please send a message. First register this number as Sadhana Mandira. And send a message. Please add my number. That much you send a message to them. The administration will register it in the message bank and you will get all our informations. And again remember your homework. One is sharing, and of course I am sure, I have lot of trust in you that you would have started the calls, minimum 5 calls, and as per your convenience, you may make calls. Om Shanti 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 Harihi Om Shri Gurubhyo Namaha Harihi Om. Sahasranama has not ended. Phalashruti is there tomorrow, day after. Please join us. Hari Om.